इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादोपाध्यायः। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी G7 शिखर सम्मेलने भागं ग्रहीतुं केनडा देशं प्रति गमिष्यति। ऊर्जा सुरक्षायाः प्रौद्योगिक्याश्च वैश्विक समस्यानां विषये सः तत्र चर्चां करिष्यति। G7 राष्ट्राणां नेतारः इस्रायेल देशस्य आत्मरक्षायाः अधिकारः अस्तीति सुनिश्चय्य पश्चिम एशिया देशे शान्तिं स्थिरतां चानेतुं प्रतिबद्धतां प्रकटितवन्तः। अमेरिका देशस्य राष्ट्रपतिः डोनाल्ड ट्रम्पः अस्मिन् क्षेत्रे अद्यतनपरिवर्तनानां मध्ये शिखर सम्मेलनात् पूर्वमेव तत् स्थानं त्यक्तवान्। विदेश मन्त्रालयेन ईरान इस्रायेल देशयोः वर्तमानस्थित्योः निरीक्षणार्थं भारतीय नागरिकाणां साहाय्यार्थं च नियन्त्रणकक्षस्य स्थापना कृतास्ति। रेलमन्त्री अश्विनी वैष्णवः अद्य भारतस्य बृहत्तमस्य गतिशक्ति मल्टी मॉडल कार्गो टर्मिनल इत्यस्य उद्घाटनं हरियाणायाः मानेसरेति क्षेत्रे अकरोत्। भारतर्तुविज्ञानविभागेन अद्य सौराष्ट्रकक्षक्षेत्रयोः अतिवृष्टेः पूर्वानुमानं प्रकटितमस्ति। अपि च FIH इत्यस्य प्रो लीग इत्यस्यां हॉकी क्रीडायां भारतीय महिलादलम् अद्य लंदन नगरस्य ली व्याली हॉकी एंड टेनिस इति क्रीडाङ्गणे अर्जेंटीना देशं विरुध्य क्रीडति। अथ वार्ताः विस्तरेण। अद्य सायंकाले कनाडादेशस्य कनानास्कीस् नगरे G7 शिखर सम्मेलने प्रधानमन्त्री नरेन्द्र मोदी भागं ग्रहीष्यति। कैलगरी विमानस्थानके सम्प्राप्तौ तस्य हार्दिकं स्वागतम् अभवत्। प्रधानमन्त्री ऊर्जा सुरक्षा प्रौद्योगिक्याः आधारभूत संरचनायाः निवेशस्य च विषये चर्चायां G7 इत्यत्र भागं भजिष्यति। येन परिवर्तनशील विश्वस्य उपलब्धता सामर्थ्यञ्च सुनिश्चिता भवेत्। शिखर सम्मेलनावधौ प्रधानमन्त्री G7 देशानां नेतृभिः सह विचारविनिमयं करिष्यति। कनाडादेशस्य प्रधानमन्त्री मार्क कार्नी इत्यनेन सह विभिन्न द्विपक्षीय विषयेषु उपवेशनं सह विधास्यति। सः अन्यैः आमन्त्रितैः देशैः अन्ताराष्ट्रिय संघटन प्रमुखैश्च सह महत्वपूर्ण वैश्विक विषयेषु विचाराणाम् आदानप्रदानं करिष्यति। दशकेऽस्मिन् प्रधानमन्त्रिणः मोदिनः कनाडादेशस्य प्रथमा यात्रा अस्ति। 15-द्विसहस्रतमे वर्षे अन्तिमयात्रावधौ द्विपक्षीय सम्बन्धाः सामरिक सहभागितायाः स्तरं च संवर्धितमासीत्। अमेरिकादेशस्य राष्ट्रपतिः डोनाल्ड ट्रम्पः G7 शिखर सम्मेलनात् पूर्वमेव निर्गत्य इस्रायेल ईरान देशयोर्मध्ये तीव्र संघर्षस्य मध्ये वाशिंग्टन नगरं प्राप्तवान्। अत्रान्तरे विश्वनेतृभिः पश्चिम एशिया देशे डी-एस्केलेशन इत्यस्य आग्रहाय संयुक्त वक्तव्यस्य प्रकाशनात् कतिपय होराणामनन्तरम् एव एतत् कार्यम् अभवत्। ईरान इस्रायेल देशयोः वर्तमानस्थितौ विदेश मन्त्रालयेन स्थित्याः निरीक्षणार्थं भारतीय नागरिकाणां साहाय्यार्थं च 7 दिवसात्मकस्य अहोरात्र्योः नियन्त्रणकक्षस्य स्थापना कृतास्ति। बहुविध सहायिका टोल फ्री इति संख्या च प्रकाशितास्ति। संख्यास्ति 1-800-11-8797 इति। अनेनैव सह ईमेल व्हाट्सएप आदीनामपि व्यवस्था विहितास्ति। रेलमन्त्री अश्विनी वैष्णवः अद्य भारतस्य बृहत्तमस्य गतिशक्ति मल्टी मॉडल कार्गो टर्मिनल इत्यस्य उद्घाटनं हरियाणायाः मानेसरेति क्षेत्रे अकरोत्। अस्मिन् अवसरे श्रीवैष्णवः अधोरेखितवान् यत् 45 एकड़ इति परिमितेषु क्षेत्रेषु विस्तृते कार्गो टर्मिनल इत्यत्र 4.5 लाख परिमितानां वाहनानां वहनक्षमता अस्ति। सः अवदत् यत् 800 परिमितानि मल्टी मॉडल कार्गो टर्मिनल्स इति अधुना सिद्धानि सन्ति। एक बड़ा चेंज आया है गतिशक्ति कार्गो टर्मिनल 2021 में करीब दिसंबर के महीने में रिफॉर्म्स किए गए और पूरे प्रोसेस को इतना सिंप्लीफाई किया कि आज इतने शॉर्ट टाइम फ्रेम में 108 मल्टी मॉडल कार्गो टर्मिनल बन के रेडी हो चुके हैं। और आज जिस टर्मिनल में हम लोग हैं
वो वन ऑफ द लार्जेस्ट है, 45 एकड़ जमीन में बना है और करीब 4.5 लाख कार को यहाँ से कैरी करने की कैपेसिटी है। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर मोबाइल ऐप इत्यत्र अपि उपलब्धो भविष्यति। भारतर्तु विज्ञान विभागेन अद्य सौराष्ट्र कच्छ क्षेत्रयोः अतिवृष्टेः पूर्वानुमानं प्रकटितमस्ति। देशस्य अन्येषु केषुचित् भागेषु यथा सौराष्ट्र कच्छ पश्चिमबंगाल ओडिशा बिहार झारखंड राज्येषु आगामिषु 24 होरासु तीव्र वज्रपातैः सह प्रचण्डवृष्टिः निरन्तरं भविष्यति इति अनुमीतमस्ति। विभागेनोक्तं यत् बिहारे झारखंडे मध्यप्रदेशे राजस्थाने च अद्य वज्रपातस्य विद्युद्योतनस्य च संभावना वर्तते। अद्य अपराह्णे दिल्ली क्षेत्रे वर्षा अभवत् येन ग्रीष्मस्य तप्तातापे न्यूनता आगता। नोएडा गुरुग्राम नगरयोः केषुचित् भागेषु तीव्रवायुना सह प्रचण्डवृष्टिः अभवत्। ऋतुविभागेन शुक्रवासरपर्यन्तं हरियाणा पंजाब उत्तरप्रदेशैः सह दिल्ली एनसीआर इति क्षेत्रे झञ्झावातं समेत्य लघुतः मध्यमवृष्टेः पूर्वानुमानं प्रकटितमस्ति। सद्यः एव जातायाम् अहमदाबाद विमानदुर्घटनायां प्रायः 62,100 यावत् मृतानां डीएनए इति परीक्षणं सफलतापूर्वकं जातम्। गुजरातस्य गृहराज्यमन्त्री हर्ष संघवी अद्य सोशल मीडिया इत्यत्र लिखिते सन्देशे सूचनां प्रदत्तवान्। राज्यसर्वकारः केन्द्रीयसंस्थाभिः सह मिलित्वा न्यायिकविधि औपचारिकतां द्रुततया कुर्वन् अस्ति। सम्प्रति एयर इंडिया इत्यस्य अहमदाबादतः लन्दननगरं प्रति घातकविमानदुर्घटनानन्तरं नूतनेन सङ्केतेन सह विमानसेवा समारब्धा, परञ्च अद्य विमानस्य अनुपलब्धतायाः कारणात् यात्रा स्थगिता। उपराष्ट्रपतिः जगदीप धनखडः अद्य अवदत् यत् विकसितभारतं केवलं स्वप्नः एव न अपितु एकं निश्चितं गन्तव्यमस्ति यद्धि सुदृढज्ञानार्थव्यवस्थया सञ्चालितमस्ति। पाण्डिचेरी विश्वविद्यालयस्य छात्रैः संकायसदस्यैः कर्मचारिभिश्च सह संवादं कुर्वन् सः देशं विकसितभारतस्य दिशि नयनाय प्रमुखहितधारकत्वेन यूनां छात्राणां च महत्वपूर्णां भूमिकां प्रकाशितवान्। शिक्षायाः महत्त्वं प्रकाशयन् उपराष्ट्रपतिः अवदत् यत् शिक्षा एका महती समानतायाः कारिका अस्ति या असमानतां नष्टं करोति। श्री जगदीप धनखडः भारतस्य पारम्परिक गुरुकुलव्यवस्थायाम् आधारभूतमूल्यानां पुनरागमनस्य आग्रहपूर्वकं शिक्षायाः वस्तुकरणं व्यावसायिकीकरणं च विरुध्य सञ्चेतना अपि अददात्। ईरानदेशस्य तेहरान नगरे भारतीयदूतावासेन भारतीयछात्राः सुरक्षाकारणत्वात् नगरात् बहिः नीताः सन्ति। विदेशमन्त्रालयः एकस्मिन् वक्तव्ये अवदत् यत् अन्ये निवासिनः ये परिवहनविषये स्वावलम्बिनः सन्ति ते अपि परिवर्तमानां स्थितिं दृष्ट्वा नगरात् बहिः गन्तुं सूचिताः सन्ति। केचन भारतीयाः आर्मेनिया देशस्य सीमायाम् ईरानदेशात् निर्गन्तुं सुलभतां प्राप्तवन्तः। भारतीयदूतावासः सर्वविधसम्भवसहायतां प्रदातुं समुदायेन सह निरन्तरं सम्पर्के अस्ति। इस्राएल देशस्य सेना कथयति यत् रात्रौ ईरानदेशात् प्रेषितान् 30 ड्रोन्स् इत्यस्य आक्रमणम् अवरोधितवतीति। एतावत्पर्यन्तम् आक्रमणं न्यूनातिन्यूनं प्रभावपूर्णम् अस्तीति सेनया प्रोक्तम्। आईसीसी इत्यस्य महिलानाम् एकदिवसीय क्रिकेट क्रीडायां भारतस्य स्मृति मन्धाना 6 वर्षानन्तरं पुनः प्रथमं स्थानं प्राप्तवती। 28 वर्षीया एषा क्रीडिका 27,700 रेटिंग इति अंकैः सह दक्षिण अफ्रीका देशस्य लौरा बोलवाइट इत्येनाम् अतिक्रम्य शीर्षस्थानम् अवाप्नोत्। अन्ते FIH इत्यस्य प्रो लीग इत्यस्यां हॉकी क्रीडायां भारतीय महिलादलम् अद्य लन्दननगरस्य ली व्याली हॉकी एंड टेनिस इति क्रीडाङ्गणे अर्जेन्टिनादेशं विरुध्य क्रीडति। सम्प्रति 9 अंकैः सह 7मे स्थाने स्थितं भारतीयदलम् अंकतालिकायां द्वितीयस्थानस्थितेन अर्जेन्टिनादेशस्य दलेन सह कठिनसङ्घर्षम् अपेक्षते। इति वार्ताः।